वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायाः कृते भवद्भ्यः सर्वेभ्यः स्वागतं व्याहरामि। अहं श्रीपादसुब्रह्मण्यः हैदराबाद नगरे पोट्टि श्रीरामुलु तेलुगु विश्वविद्यालये संस्कृत विभागे आचार्यः अस्मि। अद्य ईदुदे द्विवचनं प्रगृह्यम् इति सूत्रमधिकृत्य प्रथमपाठः प्रचलिष्यति। इदानीम् अस्मिन् पाठे ये मुख्याः अंशाः वर्तन्ते तान् अधिकृत्य संक्षेपेण वदामि। प्रथमतः उपोद्घातः इति विषयः स्वीकृतः मया। अनन्तरं क्रमशः ईदुदे द्विवचनम् इति सूत्रव्याख्यानं, तस्य उदाहरणप्रदर्शनञ्च, ईदादीनां तपरकरणे प्रयोजनं, तपरस्तत्कालस्येति तत्कालानां सवर्णानां ग्रहणं यथा स्यात्, व्यक्तिपक्षे गुणानां भेदकत्वपक्षे च प्रकृतं समाधानं, प्लुतानां प्रगृह्यसंज्ञा न प्राप्नोति, प्लुतस्य असिद्धत्वात् दीर्घकालत्वात् प्लुतानां प्रगृह्यसंज्ञा सिद्धिः, सिद्धः प्लुतः स्वरसन्धिषु इति वार्तिकं, प्लुतस्य प्रकृतिभावविधानसामर्थ्यात् अयम् अंशः ज्ञाप्यते, स्वरसन्धिषु प्लुतस्य सिद्धत्वेपि प्रगृह्यसंज्ञायां तु प्लुतः असिद्धः, अतो दीर्घकालत्वात् न दोषः, अर्थात् प्लुतानां प्रगृह्यसंज्ञा प्रवृत्तौ न बाधकं। कार्यकालपक्षे पुनः दोषः प्रसज्यते। कुतः इत्युक्तौ संज्ञाशास्त्राणां विधिदेशीयत्वात् स्वरसन्धिदेशस्थत्वात् स्वरसन्धिषु प्लुतसिद्धः इति अत्रापि प्राप्नोति। अतो दीर्घकालत्वाभावात् प्लुतानां प्रगृह्यसंज्ञा न प्राप्नोति। प्लुतानां प्रगृह्यसंज्ञावचने किं प्रयोजनम् इति विचारः। प्रकृतिभाव एव प्रयोजनम् इति वक्तुं न शक्यते। प्लुतत्वादेव प्रकृतिभावसिद्धेः। तादृशरीत्या अपि, अर्थात् प्लुतत्वादेव प्रकृतिभावसिद्धिः इति रीत्यापि वक्तुं न शक्यते। यतः अप्लुतवद् उपस्थिते इत्यत्र उपस्थिते दोषः भवति। उपस्थितो नाम अनार्षः इति शब्दः अग्नी इति इत्यत्र अप्लुतवद्भावेन प्लुताश्रयः प्रकृतिभावः मास्तु, परन्तु प्रगृह्याश्रयः प्रकृतिभावः तत्र आवश्यकः। अतः प्लुतानां प्रगृह्यसंज्ञा न प्राप्नोति इति दोषः तदवस्थः। यदि पुनः दीर्घाणाम् अतपराणां प्रगृह्यसंज्ञा उच्येत इति कल्पः, तथा सति अणत्वात् एकारः एक एव सवर्णान् गृह्णीयात्, ईकारोकारौ न गृह्णीयाताम्। यदि पुनः ह्रस्वानाम् अतपराणां प्रगृह्यसंज्ञा उच्येत, तदा ह्रस्वानामपि प्रगृह्यसंज्ञा प्राप्नोति। अकुर्वहि अत्र इत्यत्र दोषः। तस्मात् दीर्घाणामेव तपराणां प्रगृह्यसंज्ञा वक्तव्या। अतः प्लुतानां प्रगृह्यसंज्ञा न प्राप्नोति। असिद्धः प्लुतः, तस्य असिद्धत्वात् तत्काला एव भवन्ति। प्लुतप्रगृह्या इत्यत्र प्लुतभावी प्रकृत्या इत्येतद् विज्ञायते इति एते अंशाः अस्मिन् पाठ्यांशे मुख्याः भवन्ति। इदानीम् अस्य सूत्रस्य उपोद्घातमधिकृत्य मया उच्यते। अस्मिन् सूत्रे ईदुदेत् द्विवचनं प्रगृह्यम् इति पदत्रयम् अस्ति। अस्य सूत्रस्य को वा अर्थः? साधारणतः ईदुदेदन्तं द्विवचनं प्रगृह्यं स्यात् इति
सिद्धान्तकौमुदीरीत्या अर्थः प्रदर्श्यते। अस्य उदाहरणञ्च हरियतौ विष्णुयमौ इत्यादि उदाहरणञ्च दीयते। तस्मिन् पाठ्य निरूपणावसरे एतत् सर्वं पुनः विवरणरूपेण मया उच्यते। अनन्तरम् ईदूदेत् इत्यत्र तपरकरणे किं प्रयोजनम् इति विचारः प्रवर्तते। तपरस्तत्कालस्येति तत्कालानां सवर्णानां ग्रहणं यथा स्यात् इति भाष्ये उक्तम्। तर्हि प्लुतानां प्रगृह्यसंज्ञा न प्राप्नोति। कुतः? अतत्कालत्वात्। दीर्घकालानामेव प्रगृह्यसंज्ञा विहिता, प्लुतानां दीर्घकालत्वाभावात् प्रगृह्यसंज्ञा न प्राप्नोति। अत्र प्लुतस्य असिद्धत्वात् दीर्घकालत्वात् प्लुतानामपि प्रगृह्यसंज्ञासिद्धिः इति समाधानं भाष्ये उक्तम्। अनन्तरम् एका आशंका कृता, सिद्धः प्लुतः स्वरसन्धिषु इति। यदि प्लुतः असिद्धः स्यात् तर्हि दीर्घकालत्वात् प्रगृह्यसंज्ञा सिद्ध्यति, परन्तु अयं विषयः सिद्धः प्लुतः स्वरसन्धिषु इति अयं विषयः ज्ञाप्यते। कथं ज्ञाप्यते? प्लुतप्रगृह्य अचिनित्यम् इति सूत्रेण प्लुतस्य प्रकृतिभावः विहितः। यदि प्रकृतिभावे कर्तव्ये प्लुतः असिद्धः स्यात् तर्हि कस्य प्रकृतिभावः स्यात्? अतः प्लुतस्य प्रकृतिभावविधानसामर्थ्यात् सिद्धः प्लुतः स्वरसन्धिषु इति विषयः ज्ञाप्यते। अनन्तरं भवतु नाम स्वरसन्धिषु प्लुतः सिद्धो भवतु नाम, परन्तु प्रगृह्यसंज्ञायां तु प्लुतः असिद्ध एव। असिद्धत्वात् दीर्घकालत्वात् प्रगृह्यसंज्ञा भवत्येव इति पुनः विचारः प्रवृत्तः। कार्यकालपक्षे अयं दोषः नास्ति इति विषयः प्रस्तुतः। कथमिति तत् विषयनिरूपणावसरे मया विवरणरूपतया दीयते। इदानीम् एकः विषयः प्रस्तुतः, प्लुतानां प्रगृह्यसंज्ञा वचने किं प्रयोजनम् इति। साधारणतः अस्माभिः एवम् उच्यते, प्रकृतिभाव एव प्रयोजनम् इति। परन्तु तथा वक्तुं नैव शक्यते। प्लुतानां प्रगृह्यसंज्ञा अनन्तरं प्रगृह्यसंज्ञाप्रयुक्तः प्रकृतिभावः इति कुतः वक्तव्यं? यतः प्लुतप्रगृह्याचिनित्यम् इति सूत्रेण प्लुतानामपि प्रकृतिभावः विहितः। अतः प्लुतत्वादेव प्रकृतिभावः सिद्ध्यतु। अतः तत्र प्रगृह्यसंज्ञावचने प्रयोजनमिति वक्तुं नैव शक्यते। परन्तु उपस्थिते दोषस्तु अनुवर्तते। अप्लुतवद् उपस्थिते इत्यत्र उपस्थितो नाम अनर्षः इति शब्दः, तत्र दोषः इति तन्निरूपणावसरे एव मया विवरणं दीयते। यदि पुनः दीर्घाणाम् अतपराणां प्रगृह्यसंज्ञा उच्येत किं भवति? तथा सति किं भवति इत्युक्तौ अण्त्वात् एकारः एक एव सवर्णान् गृह्णीयात्, इकारोकारो न गृह्णीयाताम्। इकारोकारो इति नैव वक्तव्यम्, ईकारः ऊकारश्च न गृह्णीयाताम्। कुतः इत्युक्तौ अणुदुस्सवर्णस्य च प्रत्ययः इति सूत्रेण अण् प्रत्याहारान्तर्गते ये वर्णाः अन्तर्गताः ते एव स्वसवर्णान् गृह्णन्ति। तत्र अण् प्रत्याहारे अन्तर्गतः एकारः सः गृह्णाति, तत्र विप्रतिपत्तिः नास्ति। परन्तु ईकारः ऊकारश्च तत्र न अन्तर्भूतौ। अतः ताभ्यां सवर्णग्रहणं वक्तुं नैव शक्यते। यदि पुनः ह्रस्वानाम् अतपराणां प्रगृह्यसंज्ञा उच्येत किं भवति? तत्र इदानीम् अणुदिस्सवर्णस्य च प्रत्ययः इति ग्रहणशास्त्रबलेन तैः अक्षरैः स्वसवर्णग्रहणं सम्भवति, परन्तु ह्रस्वानामपि प्रगृह्यसंज्ञा प्राप्नोति। अकुर्वहि अत्र इत्यत्रापि प्रगृह्यसंज्ञा प्राप्तिः दोषः। तस्मात् दीर्घाणामेव तपराणां प्रगृह्यसंज्ञा वक्तव्या।
एवञ्च यदा दीर्घाणामेव तप्राणां प्रगुरुसंज्ञा उच्यते प्लुतानां प्रगुरुसंज्ञा न प्राप्नोति इत्युक्तौ अत्र इदं समाधानम् असिद्धः प्लुतः तस्य असिद्धत्वात् तत्कालाय एव भवन्ति इति। अयि भोः सिद्धः प्लुतः इत्युक्तं प्लुतप्रगुह्या इत्यत्र प्लुतस्य प्रकृतिभावविधानसामर्थ्यात् इत्युक्तौ तत्र प्लुतः इत्यस्य प्लुतभावी इत्यर्थः। प्लुतभावी प्रकृत्या इति विज्ञायते, अतः प्लुतस्य असिद्धत्वेपि तत्रापि न कश्चन दोषः, तत्र ज्ञापकत्वमपि वक्तुं नास्ति आवश्यकता इति। अयम् उपोद्घातः। ईदूदेद्विवचनं प्रगुह्यम् इति प्रकृतसूत्रस्य भवतां विद्यार्थिनां सौकर्याय सिद्धान्तकौमुदीम् अनुसृत्य संक्षेपेण अर्थः विव्रियते मया। ईदूदेत् द्विवचनं प्रगुह्यम् इति पदच्छेदः ईच्च ऊच्च एच्च एतेषां समाहारः ईदूदेत् इति। द्विवचनम् इत्यस्य ईदूदेत् इति विशेषणं। विशेषणत्वात् येन विधिस्तदन्तस्य इति सूत्रेण तदन्तविधिः ईदूदेदन्तं द्विवचनं प्रगुह्यसंज्ञकं भवति इति सूत्रस्य अर्थः। नाम ईकारान्तम् ऊकारान्तम् एकारान्तञ्च यद्विवचनं तत् प्रगुह्यं भवति इति सूत्रस्य अर्थः फलितः। सूत्रस्य उदाहरणमपि मया दीयते। हरी एतौ इति प्रयोगः। हरिः हरी हरयः इति किल। हरि इति प्रथमा द्विवचनान्तं रूपम्। एवञ्च ईकारान्तं यद्विवचनम् इत्युक्तौ हरी इति शब्दः। एवञ्च हरी एतौ इत्यत्र अनेन सूत्रेण हरी इत्यस्य प्रगुह्यसंज्ञायां प्लुतप्रगुह्या अचनित्यम् इति सूत्रेण प्रकृतिभावे सन्धिकार्याणि न भवन्ति। वस्तुतः अत्र इको यणचि इति सूत्रेण यणादेशः प्राप्तः, सः यणादेशः न भवति प्रकृतिभावविधानात्। एवं विष्णु इमौ इति प्रयोगः। विष्णुः विष्णु विष्णवः इति किल। एवञ्च विष्णु इति शब्दः प्रथमा द्विवचनान्तशब्दः। एवञ्च ऊकारान्त द्विवचनस्य सद्भावात् अनेन सूत्रेण विष्णु इत्यस्य प्रगुह्यसंज्ञायां प्लुतप्रगुह्या अचनित्यम् इति सूत्रेण प्रकृतिभावे सन्धिकार्यं न भवति, विष्णु इमौ इत्येव रूपं भवति। एवमेव गङ्गे इति शब्दः स्वीक्रियताम्। गङ्गे इति एकारान्त द्विवचन विभक्तिः अत्र वर्तते। एवञ्च गङ्गे अमु इत्यत्रापि एकारान्त द्विवचनस्य सद्भावात् तस्य शब्दस्य प्रगुह्यसंज्ञायां प्लुतप्रगुह्या अचनित्यम् इति प्रकृतिभावे सन्धिकार्यं न भवति। एवं पचेते इमौ इत्यत्रापि पचेते इति एकारान्तद्विवचनस्य सद्भावात् तत्रापि प्रगुह्यसंज्ञा भवति, एचोयवायावः इति सूत्रेण अयादेशः न भवति इति एतानि उदाहरणानि। अत्र एका शङ्का भवति, सिद्धान्तकौमुद्यामेव इयं शङ्का वर्तते। मणिवोष्ट्रस्य लम्बेते इत्यादि भारतश्लोकप्रयोगे मणिव इत्यत्र मणि इव इत्यत्र कथं सन्धिकार्यं कृतम् इति शङ्का वर्तते। यतः मणिः मणि मणयः इति मणि इति शब्दः ईकारान्त द्विवचनविशिष्टः शब्दः। एवञ्च अनेन सूत्रेण मणि इत्यस्य प्रगुह्यसंज्ञायां प्लुतप्रगुह्या अचनित्यम् इति सूत्रेण प्रकृतिभावे मणि इव इति रूपेण भाव्यं, न तु सवर्णदीर्घेण मणिव इति रूपेण इति। कथम् इदं रूपं सङ्गच्छते इति शङ्का अस्ति। तत्रेदं समाधानं मणिव इत्यत्र मणि इव इति इव शब्दः नास्ति, किन्तु इवार्थे वशब्दः अथवा वाशब्दः इति। एवञ्च सवर्णदीर्घस्य अत्र
प्रसक्तिरेव नास्ति, सवर्णदीर्घः न कृतः, अतः अस्य प्रयोगस्य न कापि अनुपपत्तिः। ईदूदेद्विवचनं प्रगृह्यम् इति सूत्रे ईत् ऊत् एत् इति तपरत्वं कृतं वर्तते। किमर्थम् ईदादीनां तपराणां प्रगृह्यसंज्ञा उच्यते इति अत्र भाष्यं प्रवृत्तं वर्तते। तपरत्वं विहाय केवलम् ईकारस्य ऊकारस्य एकारस्यैव प्रगृह्यसंज्ञा विधाने किं भवति इति। तपराणाम् ईदादीनां किमर्थं प्रगृह्यसंज्ञा उच्यते इति भाष्यस्य प्रथमतः आशयः कः इति अस्माभिः ज्ञातव्यः। तत्र भिन्नकालनिवृत्तये वा अथवा गुणान्तरयुक्तग्रहणाय वा तपरत्वं स्यात् इति अस्माभिः वक्तुं शक्यते। परन्तु भिन्नकालनिवृत्तये इति कथं वक्तुं शक्यते? यतः भिन्नकालग्रहणप्रसक्तिः वर्तते चेत् तन्निवृत्तिः वक्तुं शक्यते। तत्र अणुदिस्सवर्णस्य च प्रत्ययः इति सूत्रे अण्प्रत्याहारान्तर्गताः ये वर्णाः अकार इकार उकारादयः तैरेव सवर्णग्रहणं भवति, न तु ईकारादिभिः सवर्णग्रहणं न भवति। तस्मिन् सूत्रे एव ग्रहणकशास्त्रं न प्रवर्तते। एवञ्च भिन्नकालग्रहणप्रसक्तेरेव भावे भिन्नकालनिवृत्तिः प्रयोजनम् इति कथं वक्तुं शक्यते? अपि च गुणान्तरयुक्तग्रहणाय वा इति प्रयोजनं वक्तव्यं तपरत्वस्य। तत्र गुणानाम् अभेदकत्वपक्षे गुणान्तरयुक्तस्य ग्रहणं सहजतया एव भवति। येन केनापि गुणेन उच्चारितो भवेत् सः वर्णः, परन्तु गुणाः अभेदकाः इति पक्षस्य स्वीकारात् तद्भिन्नगुणयुक्तस्यापि वर्णस्य ग्रहणं भविष्यत्येव। अतः गुणान्तरयुक्तग्रहणाय अपि तपरत्वम् इति वक्तुं नैव शक्यते। अतः किमर्थम् ईदादीनां तपराणां प्रगृह्यसंज्ञा उच्यते इति प्रवृत्तस्य भाष्यस्य इदं हृदयम्। इदानीं किं प्रयोजनम् इति विचार्यते। तपरस्तत्कालस्येति तत्कालानां सवर्णानां ग्रहणं यथा स्यात् इति। तत्कालानाम् उदात्तानुदात्त स्वरितानां दीर्घाणां ग्रहणं यथा स्यादिति। इदं समाधानं व्यक्तिपक्षे गुणानां भेदकत्वपक्षे इति अस्माभिः मन्तव्यम्। अपि च अन्यः विषयः मया वक्तव्यः। तपरस्तत्कालस्येति सूत्रे अण्ग्रहणं नानुवर्तते। अतः योऽयं तात्परः तः परः यस्मात् सः यः कोऽपि भवतु, तपरः तत्कालस्य तपरेण तत्कालस्य ग्रहणं भवति इति सूत्रस्य अर्थः सम्पन्नः भवति। इदानीं किं भवति? अत्र तपरत्वाभावे व्यक्तिपक्षे यद्गुणविशिष्टस्य उच्चारणं भवति तद्गुणविशिष्टस्यैव ग्रहणं स्यात्, तद्भिन्नगुणविशिष्टस्य ग्रहणं न स्यात्। एवं गुणानां भेदकत्वपक्षेपि गुणाः भेदकाः इत्युक्तौ योऽयं गुणः तत्र उच्चारितः तद्गुणविशिष्टस्यैव ग्रहणं स्यात्, तद्भिन्नगुणविशिष्टस्य ग्रहणं न स्यात्। यदि तपरत्वं क्रियते चेत् तर्हि तपरस्तत्कालस्य इति सूत्रेण तत्कालानां
भिन्नगुणविशिष्टानाम् अपि दीर्घाणां ग्रहणं सम्भवति। वस्तुतः इदमपि एकः विशेषः अस्माभिः ज्ञातव्यः। इदं प्रयोजनं सङ्गच्छते, परन्तु ईदूतो ईकारविषये ऊकारविषये एव इदं प्रयोजनमिति अस्माभिः मन्तव्यम्। एकारांशे एदंशे तु नास्ति इदं प्रयोजनमिति। कुतः इत्युक्तौ तत्र अणुदिस्सवर्णस्य च प्रत्ययः इति सूत्रं प्रवर्तते एव। यतः अण्प्रत्याहारान्तर्गतः सः वर्णः एकारः। अतः इदं प्रयोजनं यदुक्तं तत् ईदूतोरेव अर्थात् ईकारविषये ऊकारविषये एव इति अस्माभिः मन्तव्यम्। ईदूदेद्विवचनं प्रगुह्यम् इति प्रगुह्यसंज्ञा विधायक सूत्रविषये कश्चन दोषः आपाद्यते। यथा ईकारस्य ऊकारस्य एकारस्य च दीर्घस्य प्रगुह्यसंज्ञा इष्टा, एवं ईकार ऊकार एकाराणां प्लुतानामपि प्रगुह्यसंज्ञा इष्टा। इदानीं तपरत्वं कृतं, तपरत्वस्य प्रयोजनमपि अस्माभिरुक्तम्। एवञ्च दीर्घकालानामेव ईकार ऊकार एकाराणां प्रगुह्यसंज्ञा सिद्ध्यति। प्लुतानां दीर्घकालत्वाभावात् तेषाम् ईकार ऊकार एकाराणां प्रगुह्यसंज्ञा न प्राप्नोति इति दोषः अत्र वर्तते। अत्रेदं समाधानं भवितुमर्हति। ईदूदेद्विवचनं प्रगुह्यम् इति प्रगुह्यसंज्ञायां कर्तव्यायां प्लुतशास्त्रम् असिद्धम् इति। तथा हि पूर्वत्रासिद्धम् इति शास्त्रम्। सपादसप्ताध्यायीस्थे कार्ये कर्तव्ये त्रैपादिकं कार्यम् असिद्धं स्यात् इति तस्य सूत्रस्य अर्थः। इदानीं सपादसप्ताध्यायीस्थं शास्त्रम् इत्युक्तौ ईदूदेद्विवचनं प्रगुह्यमिति प्रगुह्यसंज्ञाविधायकं शास्त्रम्। त्रैपादिकं शास्त्रम् इत्युक्तौ दूराद्भूते च इत्यादि प्लुतविधायकं शास्त्रम्। एवञ्च ईदूदेद्विवचनं प्रगुह्यमिति प्रगुह्यसंज्ञा शास्त्रं प्रति प्लुतशास्त्रम् असिद्धमिति कृत्वा सः प्लुतः दीर्घकाल एव भवति। अतः प्लुतानामपि प्रगुह्यसंज्ञा सिद्ध्यति इति समाधानं भवितुमर्हति। अनन्तरम् एका आशंका कृता। सिद्धः प्लुतः स्वरसन्धिषु इति। प्लुतप्रगुह्य अचिनित्यम् इति सूत्रेण प्लुतस्य प्रकृतिभावः विधीयते। यदि प्रकृतिभावे कर्तव्ये प्लुतः असिद्धः भवेत् तर्हि प्लुतस्यैव अभावात् तस्य प्रकृतिभावविधानं व्यर्थं स्यात्। अतः प्लुतस्य प्रकृतिभावविधानसामर्थ्यात् अयमंशः ज्ञाप्यते सिद्धः प्लुतः स्वरसन्धिषु इति। एवञ्च किमागतं, यदा प्लुतः सिद्धः तस्य दीर्घकालत्वाभावात् प्रगुह्यसंज्ञायाः अप्राप्तिः दोषः तदवस्थितः इति अस्माभिः मनसि ध्यातव्यम्। इदानीं प्रकृतिभावविधानसामर्थ्यात् प्लुतस्य सिद्धत्वम् उक्तं किल, ज्ञापने किं प्रयोजनम् इति विषयः अवान्तरविषयः मध्ये भाष्ये प्रस्तुतः। तम् अधिकृत्य अहं वदामि। ज्ञापने इदमेव प्रयोजनम् अप्लुतादप्लुते इत्येतन्न वक्तव्यं भवति इति। अतोरोरप्लुतादप्लुते इति सूत्रे अतो रोः इत्येतावन्मात्रेण अलम् अप्लुतादप्लुते इति
नैव वक्तव्यं कदा यदि प्लुतस्य सिद्धत्वम् उच्येत इति। तद्विषयकथनात् प्राक् प्रथमतः अतोरोरप्लुतादप्लुतेति सूत्रमधिकृत्य किञ्चित् अहं प्रस्तौमि। शिवस् अर्च्यः इति स्थिते ससजुषोरुः इति सूत्रेण ऋत्वे शिवर् अर्च्यः इति स्थिते अतोरोरप्लुतादप्लुतेति सूत्रेण ह्रस्वाकारात् परस्य रोः ह्रस्वाकारपरकत्वेन उत्वे शिवा उ अर्च्यः इति जाते आद्गुणः इति सूत्रेण गुणे शिवो अर्च्यः इति जाते एङः पदान्तादति सूत्रेण पूर्वरूपे शिवोर्च्यः इति रूपं भवति। अस्मिन् सूत्रे नाम अतोरोरप्लुतादप्लुते इति सूत्रे अप्लुतात् इति पदाभावे ये हि शुश्रोता अत्र स्नाहि इत्यत्रापि उत्वं प्रसज्यते इति। शुश्रोतार् अत्र इत्यत्रापि उत्वं प्रसज्यते तद्वारणार्थम् अप्लुतादिति उक्तम्। अयं प्लुत एव भवति अप्लुतः न भवति इति कृत्वा उत्वं न भवति। एवम् अप्लुते इति पदाभावे तिष्ठतु पय आग्निदत्त इत्यत्रापि तिष्ठत् पयस् पयर् इत्यवस्थायां रोः उत्वापत्तिः तद्वारणार्थम् अप्लुते इत्युक्तम्। अप्लुते इति पदसत्वे प्लुतपरकत्वेन अत्र उत्वं न प्रसक्तं भवति। इदानीं यदि स्वरसन्धिषु प्लुतः सिद्धः इति ज्ञाप्यते चेत् तस्मिन् सूत्रे अप्लुतादप्लुते इति नैव वक्तव्यं भवति। यतः ये हि शुश्रोता अत्र स्नाहि इत्यत्र एवं तिष्ठतु पय आग्निदत्ता इत्यत्र ह्रस्वाकार पररोहभावात् प्रथमस्थले एवं ह्रस्वाकार परकत्वाभावात् द्वितीयस्थले उत्ववारणे अप्लुतादप्लुते इत्येतत् नैव वक्तव्यं भवति। तत्र उभयत्रापि अतः अति इति तपरत्वादेव उत्ववारणं सम्भवति। एवञ्च इदमेव प्रयोजनं सिद्धः प्लुतः स्वरसन्धिषु इति ज्ञापनस्य इदमेव प्रयोजनम् अप्लुतादप्लुते इति नैव वक्तव्यं भवति सूत्रस्य लाघवं भवति इति। एवञ्च यदा प्लुतस्य सिद्धत्वम् अस्माभिः उक्तं तदानीं प्लुतानां प्रगृह्यसंज्ञा न प्राप्नोति इति विषयः अनुवर्तते। दीर्घकालत्वाभावात् इति तत्र हेतुः। अत्र इदं समाधानम् अयुभोः स्वरसन्धिषु प्लुतः सिद्धो भवतु नाम प्रगृह्यसंज्ञायां कर्तव्यायां तु प्लुतः असिद्ध एव। अतः प्लुतस्य असिद्धत्वात् दीर्घकालत्वात् प्लुतानां प्रगृह्यसंज्ञा सिद्ध्यति। परन्तु पूर्वोक्तरीत्या वक्तुं नैव शक्यते। प्लुतानां प्रगृह्यसंज्ञायाः अप्राप्तिः यः दोषः सः अनुवर्तते। कथं? कार्यकालं संज्ञा परिभाषं कार्यकालपक्षाश्रयणेन अयं दोषः अनुवर्तते। संज्ञा च परिभाषा च एतयोः समाहारः संज्ञापरिभाषं कार्येण काल्यते स्वसन्निधिं प्राप्यते इति कार्यकालं। संज्ञाशास्त्राणां परिभाषाशास्त्राणां च विधिदेशेषु उपस्थितिः विधिवाक्यैकवाक्यता स्वीकारेण तेषाम् अर्थबोधः इति। एवञ्च ईदुदेद्विवचनं प्रगृह्यम् इत्यादि संज्ञाशास्त्रमपि
कुत्र उपस्थितं भवति? विधिदेशे उपस्थितं भवति। एवञ्च यदा स्वरसन्धिषु प्लुतः सिद्धः इति उक्तं, स्वरसन्धि सूत्राणि विधिशास्त्राणि। प्लुतप्रगृह्याचिनित्यम् इति सूत्रं स्वीक्रियताम्। तत्र प्रगृह्यस्य प्रकृतिभावः उक्तः। तत्र ईदुदे द्विवचनं प्रगृह्यम् इति शास्त्रम् उपस्थितं भवति। एवम् अन्यत्रापि। एवञ्च स्वरसन्धि देशस्थत्वम् अस्य प्रगृह्यसंज्ञाशास्त्रस्य सिद्धमिति कृत्वा स्वरसन्धिषु प्लुतः सिद्धः इति अत्रापि प्रवर्तते। इतः प्राक् किमुक्तं? स्वरसन्धिषु प्लुतः सिद्धो भवतु नाम प्रगृह्यसंज्ञायां तु प्लुतः असिद्धः इति उक्तं। तथा नैव वक्तुं शक्यते। कार्यकालपक्षाश्रयणेन स्वरसन्धिषु प्लुतः सिद्धः इति अत्रापि अनुवर्तते। अतः प्लुतस्य सिद्धत्वात् दीर्घकालत्वाभावात् प्रगृह्यसंज्ञा न प्राप्नोति इति विषयः अथवा दोषः तदवस्थितः। अत्र मध्ये काचन चर्चा आगता महाभाष्ये। प्लुतस्य प्रगृह्यसंज्ञा न प्राप्नोति इति किल अस्माभिरुच्यते। प्रगृह्यसंज्ञायां किं प्रयोजनं प्लुतस्य इति विषयः इदानीं विचार्यते। प्लुतस्य प्रगृह्यसंज्ञायां इदमेव प्रयोजनं भवितुमर्हति। प्लुतप्रगृह्य अचिनित्यम् इति सूत्रेण प्रकृतिभावसिद्धिरेव प्रयोजनमिति। अयि भोः, प्लुतस्य प्रगृह्यसंज्ञा मास्तु, प्रगृह्यसंज्ञा प्रयुक्तः प्रकृतिभावः मास्तु, परन्तु प्लुतस्यापि प्रकृतिभावः विहितः तेन सूत्रेण, प्लुतप्रगृह्याचिनित्यम् इति सूत्रेण। एवञ्च प्लुतत्वप्रयुक्तप्रकृतिभावः सिद्ध्यत्येव। प्रगृह्यसंज्ञाप्रयुक्तप्रकृतिभावः न सिद्ध्यति, अङ्गीकुर्मः, परन्तु प्लुतत्वप्रयुक्तप्रकृतिभावस्तु सिद्ध्यत्येव इति एकः विषयः मध्ये आगतः। परन्तु नैव वक्तुं शक्यते प्लुतत्वप्रयुक्तप्रकृतिभाव एव सिद्ध्यति तेनैव अलम् इति नैव वक्तुं शक्यते। यत्र प्लुतत्वप्रयुक्तप्रकृतिभावः न सिद्ध्यति तत्र प्रगृह्यसंज्ञाप्रयुक्तप्रकृतिभावः अवश्यम् अङ्गीकर्तव्यः भवति। कुत्र? उपस्थिते इति। उपस्थिते दोषप्रसङ्गः इति विषयः इदानीं प्रस्तूयते। अप्लुतवद् उपस्थिते इति। योऽयम् अनार्षः इति शब्दः स एव उपस्थितः, तस्मिन् परे प्लुतः अप्लुतवद् भवति इति सूत्रस्य अर्थः। उदाहरणम् अग्नि इति ईकारः प्लुतः। अत्र इति शब्दः उपस्थितः अर्थात् अनार्षः इति शब्दः। एवञ्च तस्मिन् परे अग्नि इति ईकारस्य अनेन सूत्रेण, ईकारस्य प्लुतस्य अनेन सूत्रेण अर्थात् अप्लुतवद् उपस्थिते इति सूत्रेण अप्लुतवद्भावः विहितः। एवञ्च अप्लुतवद्भावे प्लुतत्वप्रयुक्तप्रकृतिभावः कथं सिद्ध्यति? न सिद्ध्यति। तत्र यदि प्रगृह्यसंज्ञा स्यात् तर्हि प्रगृह्यसंज्ञाप्रयुक्तप्रकृतिभावः सिद्ध्यति। अतः प्लुतानां प्रगृह्यसंज्ञायां प्रयोजनं वर्तते एव। एवञ्च इदानीं किमागतं? तपरत्वसद्भावे ईदुदे द्विवचनं प्रगृह्यम् इति सूत्रे तपरत्वसद्भावे प्लुतानाम् अतत्कालत्वात् नाम दीर्घकालत्वाभावात् प्रगृह्यसंज्ञा न प्राप्नोति इति दोषः तदवस्थः। यदि पुनः दीर्घाणाम् अतपराणां प्रगृह्यसंज्ञा उच्यते चेत्
किं भवति इति विचारयामः। त्रिषु स्थलेषु ईकारविषये, ऊकारविषये, एकारविषये च तपरत्वं त्यज्यते। अतपराणामेव तेषां प्रगृह्यसंज्ञा विधीयते। एवञ्च इदानीम् इष्टसिद्धिः कथं भवति इति पश्यामः। आकृतिपक्षः आश्रियते। ईत्व आकृतिः, ऊत्व आकृतिः, एत्व आकृतिः, तादृश आकृत्याश्रयस्य प्लुतस्यापि प्रगृह्यसंज्ञा सिद्ध्यति इति समाधानम्। दीर्घोच्चारणाच्च प्रयत्नाधिक्यात् ह्रस्वानां तु प्रगृह्यसंज्ञा न भविष्यति इति एवं वक्तुं शक्यते किल। दीर्घाणाम् अतपराणां प्रगृह्यसंज्ञा कथने न कोऽपि दोषः इति वक्तुं शक्यते किल इत्युक्तौ तथा वक्तुं न शक्यते। तदानीं किं भवति, अतपरत्वे एकारः एक एव सवर्णान् गृह्णीयात्। यतः अणुदिस्सवर्णस्य च प्रत्ययः इति अण्प्रत्याहारान्तर्गतः एकारः इति कृत्वा ईकारोकारौ न गृह्णीयाताम्। तयोः अण्प्रत्याहार अनन्तर्भावात्। अपि च भवद्भिः किमुच्यते, आकृतिपक्षे न दोषः इति उच्यते, परन्तु तथा नैव वक्तुं शक्यते। आकृतिपक्षेपि इष्टसिद्धिः नैव भवति। यतः तत्र दीर्घोच्चारणं वर्तते इति कृत्वा ईत्व आकृति विशिष्टः वर्णः इत्युक्तौ दीर्घ एव स्वीकर्तव्यः। यथा गां कृशम् आनय इत्युक्तौ तादृश गौरेव आनीयते, कृशत्वविशिष्ट गौरेव आनीयते, न तु कृशत्वाभावविशिष्टः अकृशः। एवमेव आकृतिपक्षेपि नैव इष्टसिद्धिः इति कृत्वा दीर्घाणाम् अतपराणां प्रगृह्यसंज्ञा कथनेपि दोषः प्लुतानां प्रगृह्यसंज्ञाप्राप्तिरूपदोषः अनुवर्तते एव। प्लुतानां प्रगृह्यसंज्ञा सिद्ध्यर्थम् अन्यः उपायः इदानीम् आलोच्यते। यदि पुनः ह्रस्वानाम् अतपराणां प्रगृह्यसंज्ञा उच्यते इति। ईदुदे द्विवचनं प्रगृह्यम् इति सूत्रे ह्रस्वानाम् इकार उकार एकाराणाम् अतपराणां प्रगृह्यसंज्ञा विधीयते। इदानीं किं भवति, एते त्रयः वर्णाः अण्प्रत्याहारान्तर्गतवर्णाः। एवञ्च अणुदिस्सवर्णस्य च प्रत्ययः इति ग्रहणकशास्त्रेण यथा दीर्घानां ग्रहणं भवति एवं प्लुतानामपि ग्रहणं भवत्येव। एवञ्च प्लुतानां प्रगृह्यसंज्ञा सिद्ध्यति। अथवा आकृतिपक्षेपि इदानीं न दोषः। इतः प्राक् किमुक्तं, दीर्घोच्चारणप्रयत्नाधिक्यात् आकृतिपक्षे प्लुतानां प्रगृह्यसंज्ञा नैव वक्तुं शक्यते इति तः प्रागुक्तं। परन्तु इदानीं प्रयत्नाधिक्यमपि नास्ति अस्मिन् पक्षे। इत्व आकृति विशिष्टः वर्णः इत्युक्तौ यथा दीर्घः एवं प्लुतोऽपि इति। परन्तु एवमपि नैव वक्तुं शक्यते। ग्रहणकशास्त्रेण वा अथवा आकृतिपक्षे वा इकारः यथा दीर्घं प्लुतञ्च गृह्णाति एवं ह्रस्वमपि गृह्णाति। एवञ्च ह्रस्वस्यापि प्रगृह्यसंज्ञा प्रसक्तिः दोषः। अकुर्वहि अत्र इत्यत्र इकारान्त द्विवचन सद्भावात् अकुर्वहि इत्यस्यापि प्रगृह्यसंज्ञा प्रसक्तिः। प्रगृह्यसंज्ञायां प्लुतप्रगृह्याच नित्यमिति सूत्रेण प्रकृतिभावः प्रसज्यते। अतः यणादेशः न स्यात्, अकुर्वहि अत्र इति रूपं न सिद्ध्येत्। अतः दीर्घाणामेव तपराणां
प्रगृह्यसंज्ञा वक्तव्या इति पक्षः आगतः। यदा दीर्घाणामेव तप्राणां प्रगृह्यसंज्ञा उच्यते तदानीं दीर्घाणाञ्च उच्यमाना प्रगृह्यसंज्ञा प्लुतानां न प्राप्नोति इति दोषः तदवस्थितः। एतावत्पर्यन्तम् ईदूदे द्विवचनं प्रगृह्यम् इति शास्त्रेण ईकार ऊकार एकाराणां दीर्घानां प्रगृह्यसंज्ञा सिद्धावपि प्लुतानां प्रगृह्यसंज्ञा न सिद्ध्यति इति पूर्वपक्षः आगतः। अत्रेदं समाधानम्। पूर्वत्रासिद्धमिति शास्त्रेण सपादसप्ताध्यायीस्थे प्रगृह्यसंज्ञा कार्ये कर्तव्ये त्रैपादिकस्य प्लुतस्य असिद्धत्वम्। एवञ्च प्लुतस्य असिद्धत्वात् दीर्घकालत्वात् तेषामपि प्लुतानां प्रगृह्यसंज्ञा सिद्ध्यत्येव। अयि भोः, इतः प्राक् एवमुक्तं प्लुतप्रगृह्या अचिनित्यम् इति शास्त्रेण प्लुतस्य प्रकृतिभावविधानसामर्थ्यात् सिद्धः प्लुतः स्वरसन्धिषु इति ज्ञाप्यते इति। तथा ज्ञापकत्वं नास्ति। तत्र प्लुतः इत्यस्य प्लुतभावी इत्यर्थः वर्ण्यते। प्लुतभावी प्रकृत्या स्यात् इति। एवञ्च प्लुतस्य असिद्धत्वेपि सः इदानीं प्लुतः न भवेत् अपि प्लुतभावी भवति इति कृत्वा तस्य प्रकृतिभावः सिद्ध्यत्येव। एवञ्च सिद्धः प्लुतः स्वरसन्धिषु इत्यपि नास्ति। प्लुतः असिद्धः। प्लुतस्य असिद्धत्वात् दीर्घकालत्वात् प्लुतानामपि ईदूदे द्विवचनं प्रगृह्यम् इति शास्त्रेण प्रगृह्यसंज्ञा सिद्ध्यति इति सिद्धान्तः।